सार परमाम् आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। विदधातोः लिट् उषविद जागृ लिटि परे विदधातोः विकल्पेन आम् प्रत्ययो भवति। विद लिट् उषविद जागृभ्योऽन्यतरस्याम्। अत्र अकारान्तत्वं निपात्यते, तस्मात् गुणाभावः पुगन्तलघुपधस्य इति गुणः अकारान्तनिपातनेन वार्यते। आम् लिट् अत्र अतो लोपः इति अकारस्य लोपः। विद आम् लिट् आमः इति लिटः लुक्। लिटः लुक्। विदाम् इति कृदन्तम्। कृदन्तः शब्दः। कृत्तद्धितसमासाश्च इति अस्य प्रातिपदिकसंज्ञा। पश्चात् सुबुत्पत्ति न्या प्रातिपदिका सु औजस् अम् औक्षस् इति सुप्। अत्र भूयोपि आमः इति सु इत्यस्यापि लुप्। विदाम् इति पदम्। विदाम् सुप्तिगन्तं पदम् इत्यस्य पदसंज्ञा वर्तते। इतः परं किं स्यात्? कृञ्चानुप्रयुज्यते लिटि इति लिट् परः लिट् पराः कृ भू अस् एते त्रयो धातवः अनुप्रयुज्यन्ते। आदौ कृ लिट् परस्य कृ धातोरनुप्रयोगः दृश्यते। विदाम् कृ लिट्। अत्र कश्चन प्रश्नः उदेति। कृ इत्ययं धातुः उभयपदी। अत्र कृ धातोः परस्मैपदं भवेद्वा आत्मनेपदं भवेद्वा इति पृष्टे किं वक्तव्यम्? तत्र किञ्चित् सूत्रं वर्तते। आम् प्रत्ययवत् कृञोनुप्रयोगस्य। यदि आम् प्रत्ययः
आम प्रत्ययस्य यः प्रकृतिः या प्रकृतिः सा यदि आत्मनेपदी तर्हि कृ धातोरपि आत्मनेपदं भवेत्। किन्तु तथा अत्र नास्ति। अत्र विद धातुः परस्मैपदी, तस्मात् कृ धातोरपि परस्मैपदं भवेत्। विदां कृ लिटः नल्, तिपः स्थाने नल्, नलतुसु स्थलतुस नल्वमाः चकार इति भवेत्। रूपाणि अस्य प्रक्रिया तु ज्ञायते। गोपायान् चकार इति भादिगणे अस्माभिः दृष्टम्। विदां चकार, तस्य मकारस्य अनुस्वारः मोनुस्वारः इति। विदां चकार इति भवेत्। तत्र अनुस्वारस्य वापदान्तस्य इति विकल्पेन परसवर्णादेशो भवति। तस्मात् विदां चकार इति रूपद्वयम्। कृ अनुप्रयोग पक्षे रूपद्वयम्। भू अनुप्रयोगः क्रियते चेत्, भू अनुप्रयुज्यते इति चेत् विदां बभूव, तत्रापि रूपद्वयं स्यात्। अनुस्वारस्य मकारादेशपक्षे एकं रूपं, विदां मकार बभूव। मकारादेश अभावपक्षे, परसवर्ण अभावपक्षे विदां बभूव इति अनुस्वारयुक्तं रूपम्। तथैव विदामास इत्येकमेव रूपं स्यात्, तत्र रूपद्वयं न स्यात्। तत्र अनुस्वारस्य यै मोनुस्वारः इति न स्यात्। तत्र विदामास, विदाञ्चकार, विदाञ्चक्रतुः, विदाञ्चक्रुः, एवं कृ अनुप्रयोगे इत्थं रूपाणि भवेयुः। भू अनुप्रयोगे विदां बभूव, विदां बभूवतुः, विदां बभूवुः इत्थं रूपाणि स्युः। विदामास, विदामासतुः, विदामासुः एवम्। आम् प्रत्ययस्तु विकल्पेन भवति। अत्र उषविदजागृभ्यः अन्यतरस्याम् इत्यस्ति। तस्मात् आम् विकल्पेन भवति। आम् अभावपक्षे किं स्यात्? विवेद इति भवेत्। विवेद, विविदतुः, विविदुः। विद लिट, विद नल, वित्वम, हलादिशेषः। अत्र पुगन्तलघुपधस्य च इति इकारस्य स्थाने गुणादेशो भवेत्। विवेद, विवचने विविदतुः इति भवेत्। तत्र गुणः न भवेत्। असंयोगा लिट् कित् इति तस्य कित्वं वर्तते। अतुस् इत्यस्य कित्वं भवति। कित्वात् किङिति च इति गुणनिषेधो भवति। आर्धधातुकगुणस्य निषेधो भवति। तस्मात् विविदतुः इति भवेत्। विवेद, विविदतुः, विविदुः, विविदुः उस्, विवेदिथ, विविदथुः,
विविध, विवेद, विविदिव, विविदिम एवं रूपाणि स्युः। वेदितारः सरलं, लृट् वेदिष्यति, वेदिष्यतः, वेदिष्यन्ति, लोट्, लोट् लकारेपि विकल्पेन अनुप्रयोगो भवति। विदां कुर्वन्तु इत्यन्यतरस्याम्। विदां कुर्वन्तु इति अन्यतरस्याम्। अत्र आम् अत्र अनुवृत्तिर्न अपेक्षिता, सूत्रमेव पर्याप्तम्। विदां कुर्वन्तु इति निपात्यते, इदं निपातनम्। अत्र सूत्रेण अनुपदिष्टानि कानिचित् कार्याणि सिद्धवत् प्रदर्श्यन्ते। कानि तानि कार्याणि इति चेत् विदधातोः लोटि परे आम् प्रत्ययः, उषविदजागृभ्योऽन्यतरस्याम् इति लिटि परे आम् प्रत्ययः शास्त्रेण विहितः, किन्तु लोटि परे आम् प्रत्ययः केनापि शास्त्रेण न विहितः। तद अत्र निपात्यते, सिद्धवत् प्रदर्श्यते, विधानं न क्रियते। लोटि परेपि विदधातोः विकल्पेन आम् प्रत्ययो भवेदिति नोच्यते, निपात्यते, सिद्धवत् प्रदर्श्यते। तदेकं कार्यं। लोटि परे आम् प्रत्ययः इति एकं कार्यम्। अपरं कार्यं किमिति चेत् आम् प्रत्यये परे विदधातोः इकारस्य गुणादेशो भवति, पुगन्तलघुपधस्य च इति। शास्त्रेण तु गुणः प्राप्तः, किन्तु अत्र अस्मिन् रूपे गुणः नास्ति। यद्रूपं सिद्धवत् प्रदर्श्यते तत्र गुणः नास्ति। यद्यप्याम् प्रत्ययो वर्तते तथापि गुणो नास्ति। तेन किं ज्ञायते इति चेत् आमि परे गुणाभावः निपात्यते। आमि परेपि लोटि अस्य गुणो न स्यादिति ज्ञायते। आमः अभावः निपात्यते इति। अन्यत् किञ्चित् निपात्यते वा इति चेत् आमि परे लोट्परकस्य कृधातोः अनुप्रयोगः। आमि परे न आमि परेण आमः परः, आमः परः
लोट्परकस्य कृधातोः निपात लोट्परकस्य कृधातोः अनुप्रयोगः अपि निपात्यते। ओन्ली कृ एव। भू अस्य धातोः अनुप्रयोगः अत्र न विवक्षितः। तत्र पश्यतु सूत्रं क्व वर्तते इति। विदां कुर्वन्तु इति अन्यतरस्यां वेत्तेर्लोटि आम गुणाभावः लोटः लुक् लोडन्तकरोत्यनुप्रयोगश्च वा निपात्यते। वेत्तेः लोटि, वेत्तेः नाम विदधातोः इत्यर्थः। विद ष्टिप् प्रत्ययान्तं, विदधातोः ष्टिप् प्रत्ययान्तं रूपं वेत्तिः इति। तस्य पंचमी वेत्तेः इति भवेत्। पंचम्यन्तं रूपं वेत्तेः नाम विदधातोः इत्यर्थः। लोटिपरे, लोटिपरे एतानि चत्वारि कार्याणि निपात्यन्ते। प्रथमं कार्यम् आम् प्रत्ययः, अन्यथा शास्त्रेण अप्राप्तम् अत्र निपात्यते। द्वितीयं कार्यं गुणाभावः, आमि परेपि गुणः न स्यात्। तृतीयं कार्यं लोटः लुक्। चतुर्थं लोडन्तकरोत्यनुप्रयोगश्च, लोडन्तकरोति नाम कृधातोः करोति इति ष्टिप् निर्देशः। कृष्टिप् इति करोति इति भवेत्। कृधातोः ष्टिप् प्रत्ययान्तं रूपं करोति इति। करोतिः, करोतेः अनुप्रयोगः। वा निपात्यन्ते, एतानि कार्याणि विकल्पेन निपात्यन्ते। अन्यतरस्याम् इत्यस्ति सूत्रे। अन्यतरस्यां नाम अन्यतरस्यां स्थितौ इत्यर्थः। विकल्पेन, विकल्पेन एतानि कार्याणि भवेयुः। अत्र प्रथमपुरुषबहुवचनान्तं रूपं निर्दिष्टं वर्तते सूत्रे। तस्मादेवम् आशंका स्यात्, एतानि निपातनानि, एतानि कार्याणि, निपातितान्येतानि कार्याणि प्रथमपुरुषबहुवचनरूपे एव स्युः वा, सर्वेष्वपि रूपेषु भवेयुर्वा, सर्वेष्वपि पुरुषेषु वचनेषु च भवेयुर्वा, एकस्मिन्नेव पुरुषे वचने च भवेद्वा इति शंका स्यात्। तस्मादिदमुच्यते पुरुषवचने न विवक्षिते। अत्र पुरुषवचने न विवक्षिते। एकस्मिन्नेव पुरुषे प्रथमपुरुषबहुवचनान्ते रूपे एव एतानि कार्याणि भवन्ति इति न विवक्षितम्। यद्यपि तदेव निर्दिष्टम्, किन्तु तस्मिन्नेव एतानि कार्याणि भवन्ति इति न विवक्षितम्। लोटि सर्वत्र विकल्पेन एतानि कार्याणि भवन्ति इति विवक्षितम्। पुरुषवचने न विवक्षिते। लोट विदां कुर्वन्तु इत्यन्यतरस्याम्।
इदां कुर्वन्तु इत्यन्यतरस्याम् विद आम लोट आम प्रत्ययः प्रथमं कार्यम् आमिपरे विदोः विदधातोः गुणाभावः द्वितीयं कार्यं लोटः लुक् तृतीयं कार्यम् अपरं कृधातोः अनुप्रयोगः एतत् सर्वं निपातनाद् अवगम्यते। अधुना कृ लोट् अस्य किं रूपं स्यादिति अस्माभिर्द्रष्टव्यम्। लोटि परे कृ धातोः किं भवेत्? लोट इत्यस्य तिप् विद आम कृ तिप् तिप् इति कर्तरि सार्वधातुकम्। कर्तरि सार्वधातुके शप् विकल्पेन शप् प्रत्ययः प्राप्तः, किन्तु तस्य अपवादः वर्तते तनादिकृञ्भ्य उहु इति। सार्वधातुके कर्तरि धातोः प्रत्ययः परश्च तनादिकृञ्भ्यः इति धातोः इत्यस्य विशेषणं, तस्मात् धातोः इत्यस्य वचनव्यत्ययेन धातुभ्यः इति भवेत्। तनादिकृञ्भ्यः धातुभ्यः परः उहु प्रत्ययः भवति। कर्तरि सार्वधातुके परे तनादिकृञ्भ्यः धातुभ्यः। अत्र धातुपाठे कश्चन गणः वर्तते तनादयः। तनादिगणः तनुविस्तारे इति धातोः आरभ्य ये धातवः पठिताः ते तनादयः इत्युच्यन्ते। अष्टमो गणः दशगणेषु अष्टमो गणः तनादिः। तनादयः कृञ् धातुश्च। तनादयः कृञ् च तनादिकृञः तेभ्यः
धातुभ्यः सार्वधातुके परे कर्तरि सार्वधातुके परे उ प्रत्ययो भवति। उ इति प्रत्ययः। उ इति प्रत्ययः शपोपवादः। शप् प्रत्ययस्य अपवादोऽयम्। अपवादः तनादेः कृञश्च उः प्रत्ययः स्यात् शपोपवादः तनादेः धातोः कृञश्च कृञधातोश्च परः उः प्रत्ययः उ प्रत्ययो भवति। कर्तरि सार्वधातुके परे अयं शपः अपवादः। शप् प्रत्ययस्य अपवादः। कर्तरि शप् इति उत्सर्गतः प्राप्तो यः शप् तस्य अपवादः अयम् उ प्रत्ययः। उत्सर्गतः सर्वेभ्योऽपि धातुभ्यः कर्तरि सार्वधातुके परे शप् प्रत्ययः भवति। पूर्वं तु तथोक्तं, तत्र भ्वादिभ्यः शप् इति नोक्तं। सर्वेभ्योऽपि धातुभ्यः। भ्वादिभ्यः किं भवेत्? भ्वादिभ्यः धातुभ्यः किं भवेत्? क्वाप्युक्तं किम्? भ्वादिभ्यः किं भवेदिति नोक्तं। सर्वेभ्यः धातुभ्यः कर्तरि शप् भवेदिति। किन्तु भ्वादिगणे भ्वादिभ्यः धातुभ्यः शपः अपवादः कोऽपि प्रत्ययो न निर्दिष्टः। तस्मात् तत्र शप् एव भवति भ्वादिगणे। किन्तु अन्यत्र यथा अदादिगणे अधिप्रभृतिभ्यः शपः इति शपः लुक् भवति। जुहोत्यादिगणे श्लू इति लोपो भवेत्। तथैव अत्र तनादिगणे तनादिभ्यः शपः स्थाने शप् न भवेत्। शप् न भवेदेव। शप् प्राप्तः किन्तु तस्य अपवादः उ प्रत्ययो भवेत्। अयं न आदेशः। शपः स्थाने आदेशः इति न उक्तः। शपः अपवादत्वेन उ प्रत्ययो भवति। विदा तिप् तनादिकृञ्भ्य उः अत्र कश्चन सन्देहः स्यात्। कृञ्धातुरपि तनादिगणे एव पठितो वर्तते। कृधातुः कुत्र वर्तते? धातुपाठे कस्मिन् गणे वर्तते? तनादिगणे एव वर्तते, डुकृञ्करणे। किन्तु तस्मात् तनादिभ्यः उ इत्येव पर्याप्तं स्यात् सूत्रम्। तनादिकृञ्भ्यः इति कृञ्धातोः पृथक् निर्देशस्य प्रयोजनं किम् इति काचन शङ्का स्यात्। तत्र विदुषां वैमत्यं वर्तते।
किन्तु केचन विद्वांसः वदन्ति धातोः ये विकरणप्रत्ययाः अष्टाध्याय्याम् उपदिष्टाः वर्तन्ते तेषाम् अनित्यत्वं कदाचित् स्यात्। अनित्यत्वं नाम शिष्टप्रयोगेषु क्वचित् क्वचित् यः विकरणप्रत्ययः सूत्रेण उपदिष्टः, पाणिनिना उपदिष्टः, क्वचित् स एव विकरणः न स्यात् तस्मात् धातोः। तथा शिष्टः प्रयोगः क्वचित् क्वचित् दृश्यते। यथा भगवद्गीतायाः ध्यानश्लोकेषु यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः, तत्र स्तुन्वन्ति इत्यस्ति। तत्र श्नु प्रत्ययः कृतः, किन्तु ष्टु धातुः, ष्टुन्यस्तुतौ धातुः कस्मिन् गणे वर्तते? ष्टुस्तुतौ इति धातुः कस्मिन् गणे वर्तते? अग्रे पश्यतु। स्तुवन्ति इति स्यात्, तत्र श्नु प्रत्ययः न स्यात्, स्वादिगणे नास्ति। स्वादिभ्यः श्नुः। प्राप्तं किम्? ष्टुन्यस्तुतौ धातुः। स्तुन्वन्ति इति रूपं न भवेत्। तत्र श्नु प्रत्ययः तत्र न प्राप्तः, किन्तु ष्टुन्यस्तुतौ तुदादि, तुदादिगणे कः प्रत्ययः स्यात् विकरणः? तुदादिभ्यः शः इति शः प्रत्ययः स्यात्। किन्तु तत्र शः प्रत्ययो न अभवत्। स्तुन्वन्ति इत्यत्र श्नु प्रत्ययः वर्तते। तत् कथं भवेदिति चेत् विकरणप्रत्ययानाम् अनित्यत्वम् इति ज्ञायते। तन्न सूत्रेण नोक्तं, किन्तु तथा ज्ञायते। तत् कथं ज्ञायते इति चेत् अत्र कृ इति पृथक् उपदिष्टं वर्तते, तेन तथा ज्ञायते इति केचन विद्वांसः मन्यन्ते। विदां कृ तिप् तनादिकृण्यभ्य उहु। विदां कृ उ तिप्। अयं सार्वधातुः, सार्वधातुकमिदम्। इदं सार्वधातुकं भवेद्वा न वा? उ प्रत्ययः शप्रत्ययः सार्वधातुकम्। उ प्रत्ययः सार्वधातुकं भवेद्वा आर्धधातुकं भवेद्वा? तस्मादेव मया उक्तम् आदेशः न इति। अयं न आदेशः।
शित् न तिंशित् सार्वधातुकम्, अस्य सार्वधातुकसंज्ञा न भवेत्। तस्मादेव मयोक्तम् अयं न आदेशः, इदं तस्य अपवादः। आदेशश्चिदस्यापि सार्वधातुकसंज्ञा स्यात्, किन्तु कृ उ ति अस्य आर्धधातुकसंज्ञा वर्तते। इदम् आर्धधातुकम्, इदं सार्वधातुकम्। अत्र उ इति आर्धधातुकम्, इदम् अयं तस्य अङ्गः। किं भवेत्? आर्धधातुकगुणः। सार्वधातुकार्धधातुकयोः इति ऋकारस्य गुणो भवेत्। ऋकारस्य गुणः, ऋकारस्य स्थाने कः गुणः? अ इति गुणः। उरण्रपरः इति रेफादेशः। रेफः, रेफशिरस्कः अकारः। रेफः न आदेशः, रेफः आगमः, रेफशिरस्को भवति। सार्वधातुकार्धधातुकयोः उरण्रपरः विदां कर् उ कर् उ करु उति कर् उ करु इति भवेत्। विदां करु ति इति। इदं सार्वधातुकम्, इदं तस्य अंगम्। सार्वधातुकं तस्य अंगम्। किं भवेत्? सार्वधातुकार्धधातुकयोः इति भूयोऽपि अस्य उकारस्य गुणः। विदां करोति। एरुः इति इकारस्य स्थाने उकारादेशः। इदं लोट् रूपं, तस्मात् एरुः इति इकारस्य स्थाने उकारादेशः। विदां करोतु। विकल्पेन अनुस्वारः, मोनुस्वारः इति मकारस्य अनुस्वारः, अनुस्वारस्य ययि परसवर्णः इति विकल्पेन नकारः। विदां करोतु। विदां करोतु। विदां करोतु। द्विवचने किंचित् अन्यत् सूत्रम् अपेक्षते। न द्विवचने न, एकवचने एव। यदि लोट् आशिषि प्रयुज्यते तदा किं स्यात्? तत्र विदां कृ उ तु इत्यस्ति। तु तत्र एरुः इति आदौ एव उकारः आदिश्यते।
कृ उ तु इत्यस्ति। तुह्योस्तातं आशिष्यन्यतरस्याम् इति तु इत्यस्य वैकल्पिकः तातं आदेशः। तात तातं तातं इत्यस्य ङित्वं ङित्वात् अत्र गुणो न भवेत्। अत्र गुणः भवेत् विदां कर् उ तात, विदां कर् उ तात। अत्र किञ्चित् अन्यत् सूत्रं वर्तते। अकारस्य उकारादेशः सार्वधातुके अत उत्सार्वधातुके। नंबर 64110 उतः च प्रत्ययात् करोतेः ङिति अंगस्य। उतः प्रत्ययात् इति पंचम्यन्तं वर्तते, किन्तु तस्य षष्ठ्यन्ततया विपरिणामः क्रियते। करोतेः उतः प्रत्ययात् इति एतद्वयम् अंगस्य इत्यस्य विशेषणे, अंगस्य इत्यस्य विशेषणं भवति उतः प्रत्ययस्य। अंगस्य इत्यस्य विशेषणम् उप्रत्ययस्य अंगस्य इति भवेत्, किन्तु प्रत्ययः एव अंगं न भवति। तस्मात् तदन्तविधिः उप्रत्ययान्तस्य करोतेः अंगस्य। उप्रत्ययान्तस्य करोतेः अंगस्य। करोति नाम कृ धातुः ष्टिप् निर्देशः। उप्रत्ययान्तः करोतिः एव अंगम्। अंगस्य अतः अकारस्य इत्यर्थः। अतः नाम अकारस्य स्थाने उत् आदेशः किङिति सार्वधातुके परे। अत उत्सार्वधातुके उप्रत्ययान्तस्य कृञः अतः उत् सार्वधातुके किङिति। उप्रत्ययान्तस्य करोतेः नाम कृञः कृञधातोः अतः स्थाने अकारस्य स्थाने
उकारः आदेशो भवति। उत् नाम उकारः आदेशो भवति सार्वधातुके क्ङिति परे। किति ङिति च सार्वधातुके परे। विदां कृ कुरु करु तात इत्यस्ति। उप्रत्ययान्तः करोति उप्रत्ययान्तः कृञ्धातुः एतस्मात् परः ङित् सार्वधातुकं तातं ङित् सार्वधातुकं तस्मात् अत उत् सार्वधातुके। इति करोतेः कृधातोः अकारः वर्तते तस्य स्थाने उ आदेशः। विदां कुरु तात विदां कुरु तात। एवं रूपद्वयं विदां करोतु विदां कुरुतात्। द्विवचने विदां कुरुताम् इति भवेत्। तत्रापि ङित्त्वं सार्वधातुकमपित् ङित्। विदां कुरुतां विदां कुर्वन्तु कुरु अन्तु कुर्वन्तु इको यणचि इति यण्। मध्यमपुरुषे विदां कुरु इति भवेत्। उतश्च प्रत्ययादसंयोगपूर्वादिति सूत्रं वर्तते। प्रत्ययादसंयोगपूर्वात् पूर्वं दृष्टमिति मन्ये। कदा दृष्टं तत्सूत्रं? पठतु। उतश्च प्रत्ययादसंयोगपूर्वात्। शृणु तत्र दृष्टम्। असंयोगपूर्वात् प्रत्यय उतः हेर्लुक्। असंयोगपूर्वात् उप्रत्ययात् उ इति प्रत्ययः सः प्रत्ययः संयोगपूर्वः न भवेत्। तदा तस्मात् प्रत्ययात् परस्य हि इत्यस्य स्थाने लुक् भवेत् इति सूत्रम्। विदां कृ सिप् अत्र उ विदां कृ उ सिप् सेर्ह्यपिच्च इति हि। विदां कृ उ हि अत्र गुणः विदां कृ उ करु इति भवेत्। करु हेः लुक् शेर् उत न करु हि भूयोपि लिखामि।
उतश्च प्रत्ययात् संयोगपूर्वात् नंबर 64106 करुहि इत्यत्र विदाम करु इति भवेत्। तत्र हेर् लुक् अधुना किं भवेत्? किं सूत्रम्? अकारस्य स्थाने उकारः, तस्य सूत्रं किम्? अत उत् सार्वधातुके। तस्य संख्या अत उत् सार्वधातुके इति अकारस्य स्थाने उकारादेशः भवेत्। कदा भवेत्? कित् वा ङित्, खित् ङित् सार्वधातुकं भवेत्, तदैव अकारस्य स्थाने उकारादेशो भवेत्। किन्तु अत्र सार्वधातुकं वर्तते वा? तस्मादपि पूर्वं हि इत्येतत् कित् वा ङित् वा? सेर्ह्यपिच्च, अपित् सार्वधातुकमपित् ङित्, तस्मात् हि इत्येतत् ङित्। एतत् सर्वं मनसि स्थातव्यं। सार्वधातुकमपित् इति हि इत्ययं ङित्, तस्मात् ङित् सार्वधातुकम् अधुना वर्तते, किन्तु तस्य लोपः अभूत्, लुक्। अधुना अत उत् सार्वधातुके इति सूत्रं प्रवर्तेत वा न वा? अत उत् सार्वधातुके इति सूत्रं प्रवर्तेत वा न वा इति चेत् अत्र पश्यतु। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं वर्तते। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं वर्तते, किन्तु तस्याप्यपवादो वर्तते। न लुमताङ्गस्य, लुमता शब्देन लुप्ते सति अङ्गकार्यं न भवति। इदं तु अङ्गकार्यं, न लुमता अङ्गस्य। लुक् इति लुमता लोपेन लुप्तं, तत्र अङ्गकार्यं न भवेत्। न लुमता अङ्गस्य इति हि इत्यस्मिन् लुप्ते सति तदाश्रितं कार्यं न स्यात्, हि प्रत्ययाश्रितं कार्यं न स्यात्। तस्मात् अत उत् सार्वधातुके इति न भवेदिति प्राप्तं। किन्तु इदं द्वयम् अपि कार्यं कुत्र विहितम्? असिद्धवदत्राभात्, असिद्धवदत्राभात्। इदं द्वयम् अपि आभीयं कार्यम्। आभीयम् इति पूर्वं कदाचित् दृष्टम् अस्माभिः। इदं हि प्रत्ययस्य लोपः अपि आभीयम्, उकारादेशोऽपि आभीयम्। समानाश्रये आभीये कर्तव्ये अन्यत् आभीयं, समानाश्रयम् आभीयम् असिद्धवत् भवति। तस्मात् अस्मिन् कर्तव्ये, अस्मिन्नाभीये कर्तव्ये सति इदम् आभीयं कार्यं लुक् असिद्धवत् भवति। तस्मात् अत उत् सार्वधातुके इति विदाम्
विदाङ्कुरु विदां कुरु इति रूपद्वयं स्यात्। विदाङ्कुरु विदाङ्कुरु कुरुतात् अत्रापि विकल्पेन कुरुतात् आशिषि विकल्पेन कुरुतात् इति भवेत्। तातङ् आदेशः अत्रापि भवेत्। विदाङ्कुरुतं विदाङ्कुरुत उत्तमपुरुषे आडुत्तमस्य पिच्च इति आट् आगमः तस्य पित्वं वर्तते, तस्मात् कित्वं गित्वं वा नास्ति प्रत्ययस्य, ततः अत उत्सार्वधातुके इति उ आदेशः न भवेत्। विदाङ्करवाणि इति भवेत्। विदाङ्करवाणि तत्र पश्यामः। कर् आ उ आनि इत्यस्ति। आडुत्तमस्य पिच्च अस्य पित्वं वर्तते। कर् उ इत्यस्ति। अस्य पित्वात् सार्वधातुकगुणः उकारस्य गुणादेशो भवेत्। विदां करो आनि एचो यवायावः विदां करवानि इति भवेत्। अट् कुप्वाङ्नुं यवायेपि तत्तु नत्वं भवेत्। विदां करवाणि संधिः। विदाङ्करवाणि विदाङ्करवाणि इति रूपद्वयम्। विदाङ्करवाणि विदाङ्करवाव विदाङ्करवाम। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।